यत्र यत्र रघुनाथकीर्तनम् तत्र तत्र कृतमस्तकाञ्जलिम् बाष्पवारिपरिपूर्णलोचनम् मारुतिम् नमत राक्षसान्तकम् आञ्जनेयमतिपाटलाननम् काञ्चनाद्रिकमनीयविग्रहम् पारिजाततरुमूलवासिनम् भावयामि पवमाननन्दनम् मनोजवम् मारुततुल्यवेगम् जितेन्द्रियम् बुद्धिमताम् वरिष्ठम् स्वादात्मजम् वानरयूथमुख्यम् श्रीरामदूतम् शिरसा नमामि बुद्धिर्बलम् यशोधैर्यम् निर्भयत्वमरोगता अजार्ज्यम् वाक्पटुत्वम् च हनुमत्स्मरणाद् भवेत् हनुमानञ्जनासूनुर्वायुपुत्रो महाबलः राणेष्टः फल्गुणः सखः पिङ्गाक्षोमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवश्च दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठेन्नित्यम् यात्राकाले विशेषतः तस्य मृत्युभयम् नास्ति सर्वत्र विजयी भवेत् राजद्वारे महाघोरे भयम् नैवारिसङ्कटे ब्रह्मराक्षसभूतानाम् भयलेशो न विद्यते।